प्रथमस्कन्धः। अथ प्रथमोऽध्यायः। जन्माद्यस्य यतोऽन्वयात् जन्माद्यस्य यतोऽन्वयात् जन्माद्यस्य यतोऽन्वयात् इतरतश्चार्तेष्वभिज्ञस्वराट् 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 तेने ब्रह्महृदाय आदिकवये तेने ब्रह्महृदाय आदिकवये तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः मुह्यन्ति यत्सूरयः मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो तेजो वारिमृदां यथा विनिमयो तेजो वारिमृदां यथा विनिमयो यत्रत्र सर्गो मृषा यत्रत्र सर्गो मृषा यत्रत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकम् धाम्ना स्वेन सदा निरस्तकुहकम् धाम्ना स्वेन सदा निरस्तकुहकम् सत्यं परं धीमहि सत्यं परं धीमहि सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमो धर्मः प्रोज्झितकैतवोऽत्र परमो धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सताम् निर्मत्सराणां सताम् निर्मत्सराणां सताम् वेद्यं वास्तवम् अत्र वस्तु शिवदम् वेद्यं वास्तवम् अत्र वस्तु शिवदम् वेद्यं वास्तवम् अत्र वस्तु शिवदम् तापत्रयोन्मूलनम् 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 श्रीमद्भागवते महामुनिकृते श्रीमद्भागवते महामुनिकृते श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः किं वा परैरीश्वरः किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिः तत्क्षणात् शुश्रूषुभिः तत्क्षणात् शुश्रूषुभिः तत्क्षणात् निगमकल्पतरोर्गलितं फलम् निगमकल्पतरोर्गलितं फलम् निगमकल्पतरोर्गलितं फलम् शुकमुखात् अमृतद्रवसंयुतम् शुकमुखात् अमृतद्रवसंयुतम् शुकमुखात् अमृतद्रवसंयुतम् पिबत भागवतं रसमादयम् पिबत भागवतं रसमादयम् पिबत भागवतं रसमादयम् मुहुरहो रसिका भुवि भावुकाः मुहुरहो रसिका भुवि भावुकाः मुहुरहो रसिका भुवि भावुकाः नैमिषे निमिषक्षेत्रे नैमिषे निमिषक्षेत्रे नैमिषे निमिषक्षेत्रे ऋषयः शौनकादयः ऋषयः शौनकादयः ऋषयः शौनकादयः सत्रं स्वर्गाय लोकाय सत्रं स्वर्गाय लोकाय सत्रं स्वर्गाय लोकाय सहस्रसममासत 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 त एकदा तु मुनयः त एकदा तु मुनयः त एकदा तु मुनयः प्रातर्हुतहुताग्नयः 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 सत्कृतं सूतमासीनम् सत्कृतं सूतमासीनम् सत्कृतं सूतमासीनम् पप्रच्युरिदमादरात् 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 ऋषय ऊचुः ऋषय ऊचुः ऋषय ऊचुः त्वया खलु पुराणानि त्वया खलु पुराणानि त्वया खलु पुराणानि सेतिहासानि चानघ सेतिहासानि चानघ सेतिहासानि चानघ। आख्यातान्यप्यधीतानि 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 धर्मशास्त्राणि यान्युत धर्मशास्त्राणि यान्युत धर्मशास्त्राणि यान्युत यानि वेदविदां श्रेष्ठो यानि वेदविदां श्रेष्ठो यानि वेदविदां श्रेष्ठो भगवान् बादरायणः भगवान् बादरायणः भगवान् बादरायणः। अन्ये च मुनयः सूत अन्ये च मुनयः सूत अन्ये च मुनयः सूत परावरविदो विदुः परावरविदो विदुः परावरविदो विदुः। वेत्तत्वं सौम्य तत्सर्वं वेत्तत्वं सौम्य तत्सर्वं वेत्तत्वं सौम्य तत्सर्वं तत्त्वतस्तदनुग्रहात् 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 ब्रूयुस्निग्धस्य शिष्यस्य ब्रूयुस्निग्धस्य शिष्यस्य ब्रूयुस्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत गुरवो गुह्यमप्युत गुरवो गुह्यमप्युत। तत्र तत्राञ्जसायुष्मन् तत्र तत्राञ्जसायुष्मन् तत्र तत्राञ्जसायुष्मन् भवता यद्विनिश्चितम् भवता यद्विनिश्चितम् भवता यद्विनिश्चितम्। पुंसाम् एकान्ततः श्रेयः पुंसाम् एकान्ततः श्रेयः पुंसाम् एकान्ततः श्रेयः तन्नः शंसितुमर्हसि तन्नः शंसितुमर्हसि तन्नः शंसितुमर्हसि। प्रायेणाल्पायुषः सभ्य प्रायेणाल्पायुषः सभ्य प्रायेणाल्पायुषः सभ्य कलावस्मिन् युगे जनाः कलावस्मिन् युगे जनाः कलावस्मिन् युगे जनाः। मन्दाः सुमन्दमतयो मन्दाः सुमन्दमतयो मन्दाः सुमन्दमतयो मन्दभाग्या ह्युपद्रुताः मन्दभाग्या ह्युपद्रुताः मन्दभाग्या ह्युपद्रुताः। भूरीणि भूरि कर्माणि भूरीणि भूरि कर्माणि भूरीणि भूरि कर्माणि श्रोतव्यानि विभागशः श्रोतव्यानि विभागशः श्रोतव्यानि विभागशः। अतः साधोऽत्र यत्सारम् अतः साधोऽत्र यत्सारम् अतः साधोऽत्र यत्सारम् समुद्धृत्य मनीषया समुद्धृत्य मनीषया समुद्धृत्य मनीषया। ब्रूहि न श्रद्ददानानाम् ब्रूहि न श्रद्ददानानाम् ब्रूहि न श्रद्ददानानाम् येनात्मा सम्प्रसीदति येनात्मा सम्प्रसीदति येनात्मा सम्प्रसीदति। सूत जानासि भद्रं ते सूत जानासि भद्रं ते सूत जानासि भद्रं ते भगवान् सात्वतां पतिः भगवान् सात्वतां पतिः भगवान् सात्वतां पतिः। देवक्यां वसुदेवस्य देवक्यां वसुदेवस्य देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया जातो यस्य चिकीर्षया जातो यस्य चिकीर्षया। तन्नः शुश्रूषमाणानां तन्नः शुश्रूषमाणानां तन्नः शुश्रूषमाणानाम् अर्हस्यङ्गानुवर्णितुम् अर्हस्यङ्गानुवर्णितुम् अर्हस्यङ्गानुवर्णितुम्। यस्यावतारो भूतानां यस्यावतारो भूतानां यस्यावतारो भूतानां क्षेमाय च भवाय च क्षेमाय च भवाय च क्षेमाय च भवाय च। आपन्नः संसृतिं घोराम् आपन्नः संसृतिं घोराम् आपन्नः संसृतिं घोराम्। यन्नाम विवशो गृणन् यन्नाम विवशो गृणन् यन्नाम विवशो गृणन्। ततः सद्यो विमुच्येत। ततः सद्यो विमुच्येत। ततः सद्यो विमुच्येत। यद्भिबेति स्वयं भयम्। यद्भिबेति स्वयं भयम्। यद्भिबेति स्वयं भयम्। यत्पादसंशयाः सूत। यत्पादसंशयाः सूत। यत्पादसंशयाः सूत। मुनयः प्रशमायनाः। मुनयः प्रशमायनाः। मुनयः प्रशमायनाः। सद्यः पुनन्ति उपस्पृष्टाः। सद्यः पुनन्ति उपस्पृष्टाः। सद्यः पुनन्ति उपस्पृष्टाः। स्वर्धुन्यापोऽनुसेवया। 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 को वा भगवतस्तस्य। को वा भगवतस्तस्य। को वा भगवतस्तस्य। पुण्यश्लोकेड्यकर्मणः। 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 शुद्धिकामो न शृणुयात्। शुद्धिकामो न शृणुयात्। शुद्धिकामो न शृणुयात्। यशः कलिमलापहम्। यशः कलिमलापहम्। यशः कलिमलापहम्। तस्य कर्माण्युदाराणि। तस्य कर्माण्युदाराणि। तस्य कर्माण्युदाराणि। परिगीतानि सूरिभिः। परिगीतानि सूरिभिः। परिगीतानि सूरिभिः। ब्रूहि न श्रद्दधानानाम्। ब्रूहि न श्रद्दधानानाम्। ब्रूहि न श्रद्दधानानाम्। लीलया ददतः कलाः। लीलया ददतः कलाः। लीलया ददतः कलाः। अथाख्याहि हरेर्धीमन्। अथाख्याहि हरेर्धीमन्। अथाख्याहि हरेर्धीमन्। अवतारकथाः शुभाः। अवतारकथाः शुभाः। अवतारकथाः शुभाः। लीला विदधतस्वैरम्। लीला विदधतस्वैरम्। लीला विदधतस्वैरम्। ईश्वरस्यात्ममायया। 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 वयं तु न वितृप्याम। वयं तु न वितृप्याम। वयं तु न वितृप्याम। उत्तमश्लोकविक्रमे। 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 यच्छृण्वतां रसज्ञानाम्। यच्छृण्वतां रसज्ञानाम्। यच्छृण्वतां रसज्ञानाम्। स्वादु स्वादु पदे पदे। स्वादु स्वादु पदे पदे। स्वादु स्वादु पदे पदे। कृतवान् किल वीर्याणि। कृतवान् किल वीर्याणि। कृतवान् किल वीर्याणि। सह रामेण केशवः। सह रामेण केशवः। सह रामेण केशवः। अतिमर्त्यानि भगवान्। अतिमर्त्यानि भगवान्। अतिमर्त्यानि भगवान्। गूढः कपटमानुषः। गूढः कपटमानुषः। गूढः कपटमानुषः। कलिम्मागतमाज्ञाय। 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 क्षेत्रेऽस्मिन् वैष्णवे वयम्। क्षेत्रेऽस्मिन् वैष्णवे वयम्। क्षेत्रेऽस्मिन् वैष्णवे वयम्। आसीना दीर्घसत्रेण। आसीना दीर्घसत्रेण। आसीना दीर्घसत्रेण। कथायां सक्षणा हरेः। कथायां सक्षणा हरेः। कथायां सक्षणा हरेः। त्वं नः सन्दर्शितो धात्रा। त्वं नः सन्दर्शितो धात्रा। त्वं नः सन्दर्शितो धात्रा। दुस्तरं निस्तितीर्षताम्। दुस्तरं निस्तितीर्षताम्। दुस्तरं निस्तितीर्षताम्। कलिं सत्त्वहरं पुंसाम्। कलिं सत्त्वहरं पुंसाम्। कलिं सत्त्वहरं पुंसाम्। कर्णधारैवार्णवम्। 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 ब्रूहि योगेश्वरे कृष्णे। ब्रूहि योगेश्वरे कृष्णे। ब्रूहि योगेश्वरे कृष्णे। ब्रह्मण्ये धर्मवर्मणि ब्रह्मण्ये धर्मवर्मणि ब्रह्मण्ये धर्मवर्मणि स्वां काष्ठाम् अधुनोपेते स्वां काष्ठाम् अधुनोपेते स्वां काष्ठाम् अधुनोपेते धर्मः कं शरणं गतः धर्मः कं शरणं गतः धर्मः कं शरणं गतः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे प्रथमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणम्। गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।